Krishna. My name is Shrishti. So, we all know that Rama is the avatar of Lord Vishnu, embodying the divine qualities of Lord Vishnu in the human form. I am going to sing Vishnu Suktam. Ato deva avantu no yato Vishnurvichakrame पृथिव्या सप्तदामभिः इदं विष्णुर्विचक्रमे त्रेधा निधदे पदं समूढमस्य पांसुरे त्रीणि पद विचक्रमे विष्णुर्गोपादाभ्यः अथो धर्माणि धारयन् विष्णो कर्माणि पश्यत अतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोर्परमं पदं सदा पश्यन्ति सूरयाः दिवि वा चक्षुराधनं विष्णोर्यत्परमं पदम्. हरे कृष्णा.